जय श्री राम जय हनुमान। बंधुगण, महाबली हनुमान जींकर एक शक्तिशाली एवं प्रभावशाली मंत्र कहबाकू जाउछि, जहा सुनिबा मात्रे आपणकर समस्त दुख दूर हेबो। श्रद्धा भक्ति एवं विश्वास रखी हनुमान जी एही मंत्र को 108 थर श्रवण कले आपणक जीवनर भाग्य बदली जिवो। हनुमान जी कृपा प्राप्ति हेबो। हनुमान जी महाराज श्री रामंकर परम भक्त अटंती, सेतिपई से अजर एवं अमर अटंती। हनुमान जी महाराज मंत्र द्वारा बहुत जल्दी प्रसन्न होइथांती। जदि हनुमान जी आपनक ऊपर प्रसन्न हो जाते तो आपनकर समस्त संकट समाप्त हो जिवो। आसंतु एही मंत्र को श्रवण करिबा ता पूर्वरु सनातन धर्म सहित जोड़ी होई रहिबा पई लिसा मोहंती मोटिवेशनल लाइफ चैनल को सब्सक्राइब करी वीडियो को गोटे लाइक निश्चय करि दियंतु एवं कमेंट रे जय श्री राम जय हनुमान निश्चय लिखंतु। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ओम नमो
रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं
रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्।
ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ
नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्। ॐ नमो नमामि दूतं रामस्य भक्तं महाबलाय भीष्टदातारं सर्वसुखधनं ददातु हनुमते च प्रचोदयात्।